पुनातो पुण्डरीकाख्य पुनातो पुण्डरीकाख्य पुनातो स्वस्ति न इन्द्रो वृद्धतरावा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिणो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति स्तुया विनाशाख्या पुण्यकल्याणवृद्धिदा विनायक प्रिया नित्यं त्वं च स्वस्ति ब्रुवन्तु नः यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुखशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः सङ्कल्पः ॐ विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणोऽह्नि द्वितीयपरार्धे विष्णुपदे श्रीश्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतिमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरे मुखैरथ्याः पश्चिमे दिग्भागे श्रीकाशी विश्वेश्वर साम्ब सदाशिव सन्निधौ तत्रादौ निर्विघ्नता सिद्ध्यर्थं गणेशाम्बिकयोः ध्यानं स्मरणं च करिष्ये। ॐ गणानां त्वा गणपतिं